कस्तूरी तिलकम् ललाटफलके वक्षस्थले कौस्तुभम् नासाग्रे नवमौक्तिकम् करतले वेणुम् करे कङ्कणम् सर्वाङ्गे हरिचन्दनं च कलियन् कण्ठे च मुक्तावळी गोपस्त्री परिवेष्टितो विजयते गोपालचूडामणिः विजयते गोपालचूडामणिः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्रीहर्ये नमः। नारायणीयं चतुर्दशदशकं कपिलावतारम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितं ते कथयन् सुखं निनाय। समये खलु तत्र कर्दमाख्यो द्रुहिणच्छाय भवः तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समाह्सिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलिसरोजपाणिपद्मं हसितोल्लसिताननं विभो त्वं वपुराविष्कुरुषे स्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीं दयितां न वापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुः शतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागति प्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चन निर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम्। स्वपुनः स्वदुपासन प्रभावात् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपथेषु देवहूत्या। शतवर्षमथ व्यतीत्य सोऽयं नवकन्याः समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत्। निजभर्तृगिरा भवन्निषेवा निरतायामथ देवहूत्यां कपिलस्त्वमजा यथा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने मत सर्वस्वमुपाधिसञ्जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। श्रीहरये नमः।